भजतो अलक्ष्मीर्मे नश्यतो मनसः काममाकोतिं वाचस्तत्यमशीमहे पशूनागुं रूपमन्नस्य मयिष्ठेष्टयतां यशः कर्धमेण प्रजा भूता महि सम्भव कर्धमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तु स्निग्धानि चिक्लीदवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं दामश्वं पुरुषाणः अश्वपूर्वां रथमध्यामस्ति नादः प्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मा देवी जुजताम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं धृप्तां सर्पयन्ते